नमस्कारः। स्वागतं भवतां सर्वेषाम् अस्माकं विशिष्टे कार्यक्रमे काशी तमिळ संगमम्। यत्र संगमं भवति तत्र शतसहस्रधारा आहत्य एक स्वरूपम् एव वर्तते। अतः कालिदासः अपि वदति क्वचिच्च कृष्णो रगभूषणेव भस्माङ्गरागातनूरीश्वरस्य आभाति वद्यां विभाति गंगा भिन्न प्रवाह यमुना तरंगैः। धारा तो विभिन्नाः किंतु स्वरूपम एक एव। तत साक्षात् शिव इति। अतः यथा साक्षात् शिव धारा रूपेण चलति तथा एक जन एक संस्कृति एक राष्ट्र इति अस्माकं चिन्तने आगच्छति। अतएव वेदाः वदन्ति वयं राष्ट्रे जागृह्याम पुरोहिताः। अतः अस्माकं कार्यक्रमे पुरोहिताः द्वयम् अस्ति। के अनंत महोदय सः प्रोफेसर् अस्ति, प्राध्यापकः अस्ति, तमिळ काशी संपूर्ण साहित्यस्य विद्वांसः एषः। भवतः स्वागतम् अत्र। अनन्तरं प्रोफेसर् रामराज उपाध्याय महोदयः अस्ति, सः अपि प्रोफेसर्। तस्य अर्धजीवनं तो काशी एव आसीत्। अतः काशी तमिळ संगमस्य एषः अपि विद्वानः। वयं चर्चां कुर्मः। तत्पूर्वम् एकवारं पश्यामि अस्माकं सम्पूर्णस्वरूपं काशी तमिळ संगमम्। अस्तु महोदय, काशी तमिळ संगम इदानीं बहु चर्चा अस्ति। काशी नगरे एव प्राचीनतम नगरः, संपूर्ण विश्वस्य प्राचीनतम नगरः, तथैव तमिळ। तत्र इडे अत्र महत् नगरस्य परिचर्चा। अतः एकवारं तमिळस्य वैशिष्ट्यं भवन्तः वदन्तु। सर्वप्रथमं तत्र भवतां सर्वेषां स्वागतमस्ति अस्मिन् कार्यक्रमे। प्रमोदस्य अयम् अवसरः। वस्तुतः प्राचीनभाषासु अन्यतमा भाषा भवति तमिळभाषा, वयं सर्वे जानीमः। तत्र अस्य कार्यक्रमस्य मुख्योद्देश्यं दक्षिणदेशात् आरभ्य औत्तरवादपर्यन्तं ततः प्रतिनिवर्त्य सर्वेषां स्मृतिपदम् आगच्छति अयं प्रदेशः रामेश्वरम् इत्युच्यमाने। तमिळभाषायाम् एकम् आभाणकमस्ति, काञ्च्यां जननं काश्यां मरणम् इति। तादृशरूपस्य स्वरूपस्य अस्य प्रदेशस्य अस्य काशीप्रदेशस्य बहु कालादारभ्य बहु वर्षादारभ्य प्राचीनतमा परम्परा प्रवर्तमाना अस्ति। तत्र अयं कार्यक्रमः भवति इति उक्त्वा श्रुत्वा सर्वेषां मनसि एकत्रैव संगमः काशी एवं तत्र काञ्च्याम् एवं तत्र रामेश्वरपर्यन्तम्। अयञ्च कार्यक्रमः आरभ्य अयञ्च संवत्सरः चतुर्थः संवत्सरः अस्ति। अस्मिन् मासे एव द्वितीयतारिकायां यदा चत्वारः वेदाः सन्ति तद्वत् अत्र चतुर्थः अयं संगमः आरब्धः आसीत्। तत्र भवन्तः शिक्षामन्त्रिणः एवं उत्तरप्रदेशस्य मुख्यमन्त्रिणः उभावपि मिलित्वा अयं कार्यक्रमः तत्र उपक्रमौ कृतवन्तौ। तदा आरभ्य प्रतिदिनं तावत् तत्र दक्षिणदेशे एवं औत्तरभारे च सहस्राधिकजनाः आगत्य कार्यक्रमेऽस्मिन् भागं गृहीतवन्तः। तत् श्रुत्वा दृष्ट्वा आप्लाविताः वयम्। एतादृशकार्यक्रमः नैरन्तर्यरूपेण यदि भविष्यति चेत् तदानीं विश्वस्य समग्रस्य तावत् या परंपरा अस्ति सांस्कृतिकरीत्या अपि सा परंपरा परिवर्धमाना भवति इत्यत्र नास्ति संशयः इति उक्त्वा महान् प्रमोदः भवति दासस्य। दर्शकाः एकवारं मम पृष्ठभागे पश्यन्तु। तत्र किम् इति लिखितम् अस्ति? काशी तमिळ संगमम्। तमिळ नास्ति, तमिळ। विश्वस्य लिखितरूपेण प्रथमः ग्रन्थः
वेदा ऋग्वेदे प्रथमवाक्यम् अग्निमीळे पुरोहितं प्रथमशब्दः अग्नि तत्र किं योजितं मीळे तमीळ इति अस्माकं वैशिष्ट्यम्। अतः प्राचीनतम नगरस्य काशी नगरस्य वैशिष्ट्यतां वदन्ति प्रोफेसर रामराज्य उपाध्याय महोदय। इदानीं संगमस्य चर्चा अस्ति, तर्हि तत्र भगवतः विश्वनाथस्य विषये एकः श्लोकः अहं पूर्वं वदामि। गङ्गातरङ्गरमणीयजटाकलापं गौरीनिरन्तरविभूषितवामभागं नारायणप्रियमनङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। अद्भुतम्। भगवतः विश्वनाथस्य कृपाप्रसादस्य नगरी काशी तथा च तमिळ् संगमे अस्मिन् कार्यक्रमे भवन्तः सर्वदा एवं अनुमानं कुर्वन्तु यत् काश्यां कथं तमिळ्जनानां वासः अस्ति। केदारघट्टे, हनुमानघट्टे तथा च बहूनि सूक्ष्मस्थलानि सन्ति यत्र तमिळ्जनाः प्रभूतरूपेण तत्र निवासः कुर्वन्ति। पट्टाभिरामशास्त्री मीमांसा अनुसंधान केन्द्रं तत्र अस्ति हरिश्चन्द्रघट्टे। तत्र वेदमीमांसा विषये कथम् अनुसंधानं क्रियते, तत्र न केवलं देशस्य अपि विश्वस्य ये जनाः वेदमीमांसा इत्यादिकं विषयम् अधिकृत्य अनुसंधानस्य इच्छां कुर्वन्ति, ते सर्वे तत्र गत्वा कर्तुं शक्नुवन्ति। काश्यां यदि घट्टे दर्शनं क्रियते चेत् घट्टे बहवः तमिळ्जनाः इतस्ततः ध्यानं कुर्वन्ति। तत्र पितृस्वपितॄणां कृते श्राद्धतर्पणादिकं कुर्वन्ति, तथा च तत्र श्लोकगानं तथा च शास्त्राणाम् अभ्यासः अपि कुर्वन्ति। बहु आनन्दम् आगच्छति। भगवतः विश्वनाथस्य दर्शन पथ्यां यदि वीथ्यां गच्छामः चेत् तत्र बहुजनाः सन्ति ये मिलन्ति, तथा च बहुतां जनानां परिवारः बहुकालात् पूर्वं काश्यामेव वासः करोति। अतः काश्यां मिनी तमिळ्नाडु दृश्यते। अतः मिनी तमिळ्नाडु इति कथ्यते जनाः कि इमे क्षेत्राणि सन्ति, इमानि क्षेत्राणि सन्ति, स्थलानि सन्ति यत्र प्रभूतरूपेण तमिळ्जनाः निवसन्ति वसन्ति। तथा च काश्यां मिलित्वा तेषां या संस्कृतिः अस्ति सा संस्कृतिः काश्यां कथं प्रफुल्लिता विकसिता भवति। वयं सर्वे काशीस्थाः ये जनाः सन्ति ते अस्माकं देशस्य या विविधात्मिका सांस्कृतिक सभ्यता शैली अस्ति तां दृष्ट्वा स्वकीयस्य देशस्य उपरि गर्वं कुर्मः कि अस्माकं देशस्य या शैली संस्कृति अस्ति सा कथं विविधात्मिका पुष्टात्मिका अस्ति। अत्र सर्वेषां दर्शनं भवितुं शक्यते, सभ्यता संस्कृतीनां दर्शनं भवितुं शक्यते। सर्वं मिलित्वा भारतीय संस्कृति भवति। अतः काश्यां वस्तुतः ये तमिळ्जनाः सन्ति तेषां दर्शनं तथा च तेषां मेलनम् अस्माकं काशीं प्रति उत्तरक्षेत्रीयजनानां प्रति अपि स्नेहस्य अनुरागस्य वर्धनं करोति। यथा भवन्तः अस्य यदि आधारं कथं कदा जातम् इत्यस्मिन् विषये चिन्तनं कुर्वन्ति चेत् अगस्त्य ऋषेः यत् प्रभावम् अस्माकं पौराणिकशास्त्रेषु प्राप्यते तथा च तेषां कथं
काश्याम उपरि श्रद्धा आसीत् एतत् सर्वं साहित्ये यत् प्राप्यते तत् प्रमाणीभूतम् अस्ति यत् अस्माकं सर्वं गौरवम् अत्र दृश्यते। बहु सम्यक् विश्लेषणं भवन्तः कृतवन्तः। अत्र इदानीम् अहम् एकवारं पश्यामि यत् अगस्त महोदयस्य चर्चा आगता विन्ध्याचलतः सह्याद्रिपर्यन्तं। महोदयः अगस्त्यः इतः एव तत्र गतवान्। कथं तस्य कलेवरम् आसीत्, कथं तस्य प्रभावः आसीत्, एकवारम् अनन्तमहोदयेन सह चर्चां कुर्मः। अत्रापि अस्ति वैशिष्ट्यम्। अस्मिन्नेव वर्षे फरवरी मासे सर्वकारेण तत्र तत्र कोणे कोणे तावत् अगस्त्यमुनिविषये अधिकृत्य, अपि च न केवलं ते मुनयः आसन् अपि तु ते तत्र बिषक्वर्याः अपि आसन्, यदा आङ्ग्लभाषा उच्यते डाक्टर् जनाः अपि आसन् इति कृत्वा तेषां यत् वैशिष्ट्यं वाचामगोचरः। यतः ते तावत् यद्यपि तत्र मूर्त्या तावत् ह्रस्वकाराः आसन् तथापि ते महान्तः मुनयः मननशीलाः आसन्। तेषां वाचि ये शब्दाः तत् निर्गलिताः ते सर्वेपि शब्दाः अस्माकं ते मन्त्रवत् भवन्ति इत्यत्र नास्ति संशयः। इति कृत्वा एव देहल्यामेव जामिया मिलिया विश्वविद्यालये तावत् कार्यक्रमः आसीत्। तत्र ममापि कश्चन अवकाशः प्राप्तः आसीत्, अवसरः प्राप्तः। तदानीं तत्रत्याः जनाः अगस्त्यमुनिं विषयम् अधिकृत्य श्रुत्वा ते मां पृष्टवन्तः तेषां मूर्तिः उपलभ्यते वा इति। झटिति अस्माभिः सम्पादितं प्रदर्शितं च तत्र। तत्रत्याः जनाः तावत् मुग्धचकिताः आसन्। एते मुनयः न केवलं तदानीन्तनकाले दक्षिणतः आगत्य तावत्पर्यन्तं गत्वा महान् प्रयासः विहितः, प्रयत्नः विहितः। तेन सर्वेषां मनसि मुनिः इत्युच्यमाने अगस्त्यमुनीनामपि मनसि तेषां चित्रम् आगच्छति, तत्र नास्ति संशयः। तादृशमुनयः तावत् अस्माकं तावत् मार्गप्रदर्शनवन्तः अधुनापि वरीवर्ति इत्यत्र अस्माकं भागधेयमस्ति। इति कृत्वा एतादृशकार्यक्रमेषु तमिळसङ्गमकार्यक्रमेषु यथा आचार्यैः सूचितम् अस्माकं तत्र मित्रमणयः एवं तत्र मिश्रमहाभागाः अपि तमिळ इत्युच्यमाने अनन्ता वै वेदाः इत्यस्य वाक्यं तत्र या इत्यदि यत् अक्षरमस्ति तत् केवलं तमिळभाषायामेव अस्ति, परन्तु अत्र दृश्यमाने वेदेपि अस्य तत्र समानता अस्ति इति एतैः सूचितवन्तः। तत्रापि अस्ति वैशिष्ट्यम्। एवं रूपेण तत्र तमिळसङ्गमस्य इतोप्यधिकतया दक्षिणदेशे तत्र यावन्तः तत्र विषयाः सन्ति ते सर्वेपि विषयाः एतादृशकार्यक्रमरूपेण यदि वयं प्रदर्शयामः तदानीं सर्वेषां स्मृतिपदम् आगच्छति। एतादृशकार्यक्रमः अस्माकं बहूपकाराय भवति, तत्र नास्ति संशयः आचार्याः। यदा काशीनगरस्य चर्चां कुर्मः साक्षात् शिवस्य एव दर्शनं भवति, किन्तु यदा अग्रे गच्छामः चेत् भगवान् शिवस्य एकरूप अवताररूपेण रुद्ररूपेण हनुमान् महोदयः आगतः। तत्र भगवान् श्रीरामपि लङ्कापर्यन्तं यत् गतवान् तत्र अगस्त्यमुनेः मेलनम् अभवत्। अग्रे रामेश्वरम् अभवत्। नीलाम्बुजश्यामलकोमलाम्बं सीता समारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं। किन्तु भगवान् रामस्य कृते रामेश्वरस्य एकवारं चर्चा करोति चेत् बहु उत्तमं। महोदयः रामराजोपाध्याय महोदय, भगवतः रामेश्वरस्य विषये यतोहि अस्माकं द्वादशलिङ्गेषु मध्ये तेषां प्रभूतम् उत्कृष्टं स्थानमस्ति, तर्हि के न जानन्ति। तुलसीदासेन श्रीरामचरितमानसे तु लिखितं यत् लिखितं तदपि सर्वे जानन्ति। कुमार गुरु परार इति संत परंपरायाम् एकः तमिलनाडु प्रदेशस्य महान् संत आसीत् प्राचीने काले। तर्हि कंबन रामायणं भवन्तः सर्वे जानन्ति। तर्हि कंबन रामायणं तेन लिखितं। तर्हि कंबन रामायणद्वारा स्वयमेव तुलसीदासः बहु प्रभावितः आसीत्। ऋषि अगस्त्यकर शाप भवानी राक्षस भयौ रहा मुनिज्ञानी। अनेन प्रकारेण तेषाम् अगस्त्यमुनेः तपस्या कथम् आसीत्। यतोहि अस्माकं मित्रवर्यैः यद्युक्तं कि ते केवलं
महान् सन्तः न अपि तु महान् चिकित्सकः आसीत्। अहं तु वदामि ते महान् अभियान्त्रिकः आसीत्, महान् इंजीनियर आसीत्। यतोहि विमानशास्त्रं यत् प्राप्यते सर्वप्रथमम् अगस्त्येन लिखितं विमान संहिता। विमानद्वारा कथं यानं भवितुं शक्यते, कथं परिचालनं भवितुं शक्यते, विमान संहिता, भारद्वाज संहिता, एतत् सर्वं तत्र अगस्त्येन सम्पादितम्, अगस्त्येन लिखितं। तर्हि कुमारगुरुपरार महोदयेन महर्षिणा यत् प्रतिपादितं साहित्य विषय, तस्य प्रतिपादनं यद् दृश्यते महर्षे अगस्त्य विषय तथा च काशी विषय, यतोहि तेषां श्रद्धा काश्यां प्रति अतीव उत्तमा श्रद्धा आसीत्, अति हृदयात्मिका श्रद्धा आसीत्। भगवतः श्रीरामेश्वरस्य तत्र स्थापनायाः कारणं किमस्ति भवन्तः स्वयमेव चिन्तयन्तु। सत्यमेव। भगवान् श्रीराम इतः गच्छति, तथा च तत्र समुद्रनिकषे एव भगवतः श्रीरामेश्वरस्य स्थापनां कुर्वन्ति। कथं कुर्वन्ति ते? यतोहि जे रामेश्वर दर्शन करिहें, श्री रामचरितमानसे तत्र स्पष्टम् आगच्छति कि जे केपि जनाः भगवतः श्रीरामेश्वरस्य दर्शनं करिष्यन्ति ते सर्वविध पातकेन उत्तीर्णं भवितुं शक्नुवन्ति। इदानीमपि जनाः चतुर्षु तीर्थयात्रासु विषये यत् चिन्तनं कुर्वन्ति तर्हि रामेश्वरं प्रति गत्वा ते स्वयात्रा कार्यं पूर्णं कुर्वन्ति। यतोहि रामेश्वरस्य दर्शनं यद् भवति तद्दर्शनम् अस्माकं जीवने पूर्णताम् आनयति। यतोहि जीवनस्य पूर्णता कथम् अस्ति? यथा रामेश्वरस्य दर्शनं कोऽपि करोति चेत् तत्र किम् अस्ति? तत्र बहवः कूपाः सन्ति। तर्हि तत्र गत्वा अनेन कूपेन को लाभः, अनेन कूपेन के, तत्र ते जनाः सन्ति, ते एवम् उच्चारयन्ति, भवन्तः अनेन कूपेन माध्यमेन जलेन स्नानं कुर्वन्तु, अनेन एवं कुर्वन्तु। तत्र अस्माकं प्राचीने शास्त्रे लिखितमस्ति। स्मृतिकौस्तुभः एकः ग्रन्थः अस्ति, पौरोहित्यस्य आचार्यकक्षायां प्रचलति। तस्मिन् लिखितमस्ति यत् तत्र दर्शने, तत्र स्पर्शने, तत्र स्नाने ब्रह्महत्या समं पापम् अपि विनष्टं भवति। ब्रह्महत्या इत्युक्ते महान् पापः। कोऽपि जीवने एतादृशः पापः सञ्जातः यस्य तुलना न कर्तुं शक्यते, अर्थात् बहु विकट पापं। तादृशस्य पापस्य दहनं यत्र कुत्रापि भवति तत्र रामेश्वरस्य विषये शास्त्रे प्रतिपादितमस्ति। अनेन कारणेन भगवता श्रीरामेण रामेश्वरस्य स्थापनां तत्र कृतम्। अतीव आवश्यकम् अस्ति, अतीव आनन्ददायी अस्ति। अतः अस्माकं समेषां जीवनं तत्र गत्वा सफलं भवति। तेनैव प्रकारेण तत्रत्याः ये जनाः सन्ति ते भगवतः विश्वनाथं प्रति आगत्य अनंत महोदय, ऐन्द्र चान्द्र पाणिनि पतंजलि बहु जनाः सन्ति यत्र तेषां परम्परा अस्ति, वैयाकरणस्य परम्परा अस्ति, अगस्त्य अपि तत्रैव। अतः संगम साहित्ये यथा संस्कृतस्य प्रभावः, अगस्त्यस्य प्रभावः अस्माकं कृते संगम साहित्यस्य प्रभावः, एकवारं चर्चां कुर्मः। पुनरेकवारं प्रबोधस्य अयम् अवसरः, यदर्थम् अयं कार्यक्रमः तत्र आरब्धः, तेन बहु उपयोगः इत्यत्र स्थालीपुलाकन्यायेन तत्र भक्त्या, ज्ञानरीत्या, कर्मरीत्यापि त्रयाणामपि तत्र सङ्गमः तत्र काश्यां भवति इत्यत्र नास्ति संशयः। यथा काशी इत्युच्यमाने भगवतः विश्वनाथस्य स्मरणं भवति, तद्वत् तत्र अन्यदपि मन्दिरमस्ति, बिन्दुमाधवस्यापि मन्दिरमस्ति, सर्वे जानन्त्येव। यतः ये जनाः तद् दक्षिणतः गच्छन्ति तेषां कृते स्मृतिपदं स्थापयन्ति तत्रत्याः, तत्रैव समीपे एव बिन्दुमाधवस्यापि मन्दिरमस्ति, तत्रापि गत्वा आगच्छन्तु इति। तदानीं किमस्ति, तत्र शिवशब्देन यथा मङ्गलं भवति तद्वत् विश्वनाथस्य दर्शनेन तत्र यः तत्र लाभः भवति, यो लाभः भवति, स एव लाभः बिन्दुमाधवस्या भवति इति। व्याकरणविषये तावत् तत्र अगस्त्यमुनिः यथा प्राचीनं
सर्वे जानन्त्येव शिक्षा व्याकरणं छन्दो ज्योतिषं निरुक्तं तथा कल्पश्चेति षडङ्गानि वेदस्याहु मनीषिणः इति सुप्रसिद्धः अयं श्लोकः। तत्र मुखं व्याकरणम् इति कृत्वा न्यूनातिन्यूनं 35 वर्षेभ्यः पूर्वं JNU मध्ये इदं प्रथमतया तत्र एका आसीत्, तया तावत् अगस्त्यकृतव्याकरण पाणिनीकृतव्याकरण द्वयोः विषये तत्र चर्चां कृत्वा तत्र उपाधिपि प्राप्तवती आसीत् इति मया श्रुतं तदानीन्तनकाले। तादृशघनिष्ठसम्बन्धः अस्ति तमिळव्याकरणस्य एवञ्च तत्र संस्कृतव्याकरणस्यापि। व्याकरणं विना तत्र व्याक्रियन्ते शब्दाः इति यदा उच्यते तद्वत् व्याकरणस्य आवश्यकं भवति अस्माकं तत्र यद्यपि वक्तव्यं चेत्। अन्यदपि तत्र विशेषः अस्ति। सर्वे जानन्त्येव दक्षिणदेशे अधुना अयञ्च मासः शास्त्ररीत्या चापमासः इत्युच्यते, परन्तु परम्परारीत्या धनुर्मासः इत्युच्यते। तत्र 30 श्लोकाः गोदादेव्याः तिरुप्पावै इति अस्ति। अद्य तावत् पञ्चमः तत्र श्लोकः अथवा गीता भवति। ह्यस्तने या तत्र गीता आसीत् आळिमळे कण्णा इति उच्यते। तत्र सम्पूर्णगीतायां तत्र प्रत्येकस्मिन् वाक्ये या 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 इति 8 वारम् आगच्छति। तत्र आळिमळे कण्णा उण्डणी कैगरवेल् एतादृशरीत्या घनिष्ठसम्बन्धः संस्कृतव्याकरणस्य एवं प्राचीनतमिळव्याकरणस्यापि नास्ति संशयः इति तत्र दिङ्मात्रप्रदर्शनम् एतद् वक्तुम् वयम् इच्छामः। तत्र तादृशघनिष्ठता अस्ति अस्याः कार्यक्रमस्य। काशी तमिल संगमम तत्र सांस्कृतिक परंपरायाः संगमम अभवत्। इदानीमपि प्रचलति रामेश्वरे। काशी तमिल संगमम तत्र नृत्य परंपरायाः अन्यान्य परंपरायाः संगमम। ओडिसी, कथकली, भरतनाट्यम, कुचिपुडी, अनन्तरं मणिपुरी, आसामी एतत् सर्वम् आहत्य एकवारं सम्पूर्णस्थितिं पश्यति चेत् छौ, यक्षगान तत् सर्वम् आहत्य सम्पूर्ण भारतस्य स्वरूपं भवति। भारतस्य स्वरूपं भवति। यदि सङ्गमस्य परिकलां भवति तो साक्षात् शिव एव। अतः एक लघु सन्देशः भवतः काशी तमिल संगम स्वरूपेण रामराज्य महोदय। काश्यां नट्टुकोट्टै मठ अस्ति। तर्हि बहु प्राचीनं मठम् अस्ति। तस्यां ये जनाः भवन्ति पुजारीरूपेण अथवा मठाधीशरूपेण ये तत्र भवन्ति ते भगवतः विश्वनाथस्य स्वस्मिन् मठे एव आरार्तिक्यं कुर्वन्ति। अनेन प्रकारेण कुमारस्वामी मठ अपि अस्ति। यतोहि बहुविधं तत्र स्वरूपं दृश्यते। यतोहि तत्र ये जनाः विश्वनाथस्य दर्शनं प्रति आगच्छन्ति तेषां मध्ये प्रसादादिकं वितरणम् अन्यत् इमानि यानि कार्याणि भवन्ति तानि सर्वाणि कार्याणि ते मिलित्वा कुर्वन्ति। तत्र सङ्गमं दृश्यते। तत्र देशस्य विदेशस्य च ये जनाः भगवन्तः विश्वनाथस्य दर्शनं कृत्वा कर्तुम् आगच्छन्ति तेषां समेषां प्रति ते सर्वे मिलित्वा अनेन प्रकारेण यानि कार्याणि ते कर्तुं शक्नुवन्ति तानि ते कुर्वन्ति। तत्र साक्षात् रूपेण सङ्गमं दृश्यते। यतोहि या विविधात्मिका शैली अस्ति, सभ्यता अस्ति, सा सभ्यता कथम् एकीभूता भवति। यतोहि उच्यते न कि भारतदेशः किम् अस्ति, विविध जनानां विविध संस्कृतीनां तत्र समाहारः अस्ति। तर्हि वसुधैव कुटुम्बकम् इति वेदे अपि लिखितमस्ति। तर्हि तस्य समाहारः कुत्र दृश्यते? काशी तमिल संगमे दृश्यते अथवा काश्यां दृश्यते। यतोहि तत्र तमिल जनाः सन्ति। सर्वेषां जनानां कृते सर्वे मिलित्वा सर्वेषां कृते यत् किमपि सामर्थ्यमस्ति तेन रीत्या ते सर्वे परस्परं भावयन्तः श्रेयं परम् अवाप्स्यतः इति गीतायां यद् लिखितमस्ति तस्य स्वरूपं तत्र प्राप्यते। तर्हि अस्माकम् एकमेव कथनम् अस्ति यथा गीतायाम् एव आगच्छत् कि परस्परं भावयन्तः श्रेयं परम् अवाप्स्यतः। अस्माकं देशे या संस्कृति संस्कृता अस्ति तासां मध्ये परस्परम् अनेन प्रकारेण यथा काशी तमिल मध्ये संयोगः अस्ति तेनैव प्रकारेण यदि भवेत् चेत् स्नेहः सर्वेषां जनानां
न केवलं देशस्य अपितु विश्वस्यापि कल्याणं भवितुं शक्यते। यतोहि वसुधैव कुटुम्बकम् इत्यस्य तत्र साक्षात् रूपेण दर्शनं काश्यां भवति। अनन्तमहोदयः, सङ्गीतस्य विधाः काशीं प्रति गच्छति, नृत्यस्य विधा काशीं प्रति गच्छति, नाट्यविधा काशीं प्रति गच्छति, गायनस्य विधा अपि काशीं प्रति गच्छति। शिवलिङ्ग ज्योतिर्लिङ्गाः सन्ति, तत् सर्वं प्रमुखरूपेण काशी एव वर्तते। भगवान् कथं चिन्तयति, एकवारं संक्षिप्तरूपेण वदति चेत् बहु उत्तमम्। पुनरेकवारं सर्वेषाम् इदं वाक्यं स्मृतिवद् आगच्छति, नदीनां सागरो गतिः इति। तत्र यदा वा अत्र सागरे वयं गत्वा स्नानं कुर्मः, तद्वत् यदि वयं साक्षात् काशीं प्रति गच्छामः, तत्र एकवारं स्नानकरणेनैव सर्वविध तत्र या तत्र अस्माकं मनसि वा अथवा शरीरे वा तत्र दोषाः भवन्ति तत्सर्वं गच्छत्येव। कारणम् आसेतु हिमाचलमिति एकं वाक्यमस्ति। तद्वत् अधुनातनकाले न केवलम् अस्माकं भारतदेशे अपितु विदेशेपि जनाः काशी तमिळ्सङ्गं श्रुत्वा मां तत्र मम मित्रमणयः सन्ति तत्र विदेशे, ते पृष्टवन्तः तत्र भवद्भिः गतवन्तो वा इति। परन्तु समयः न प्राप्तः, तदानीं मम आह्वानम् आसीत्, परन्तु कार्यान्तरे आसम् इति कृत्वा न गतं। तथापि तैः उक्तं मया ततः तेन दृष्टं कूचिपुडी नाट्यं, भरतनाट्यं, तद्वारा तत्र सन्देशः प्राप्तुं शक्यते। एतत् सर्वं तावत् सङ्गे शक्ति कलौ युगे इति यद् वाक्यमस्ति, तत्र यथावत् वेदे तावदस्ति सङ्गच्छध्वं संवदध्वं, तद्वत् सर्वेषां तत्र कार्यक्रमाणां तत्र कलायाः अपि मानसिकरीत्या अपि अस्माकं तत्र संवर्धनं भवति, तत्र न कापि संशयः। एतादृशकार्यक्रमः यदि भवति चेत् तदानीं सर्वे जनाः मनसि तावत् तृप्ताः भवन्ति, तत्र एतदेव तत्र सन्देशः भवति इति मम तत्र दृढीयान् विश्वासः। सत्यमेव, वेदाः अपि वदन्ति, ऋग्वेदाः वदन्ति किल, सङ्गच्छद्धं संवदद्धं संवो मनांसि जानतं सर्वम् आहत्य एकः एव राष्ट्रः इति विद्वांसः जनाः अत्र आगतवन्तः। भवतः कृते बहु बहु धन्यवादः। अस्मिन् कार्यक्रमे एतावदेव, पुनर्मिलामः। धन्यवादः, नमस्कारः। संसद टीवी के और भी प्रोग्राम्स देखने के लिए सब्सक्राइब करें हमारा YouTube चैनल और हाँ, इन्हें लाइक और शेयर करना ना भूलें।